जय श्री पितृदेवता। पितृपक्ष के इन पावन क्षणों में हम सब अपने पूर्वजों के प्रति कृतज्ञता व्यक्त करते हैं, लेकिन क्या कभी आपने मन से पितरों से क्षमा मांगी? क्योंकि पितृ कृपा बिना जीवन में सुख संपन्नता अधूरी रहती है। आइए आज इस पितृ क्षमा प्रार्थना स्तोत्र के माध्यम से अपने पितरों से क्षमा याचना करें, उनका आशीर्वाद प्राप्त करें और जीवन को हर दिशाओं से सुख संपन्न बनाएं। नमः स्वधाय पितृभ्यः, नमो ब्रह्मस्वरूपिणे, अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात्, अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं, दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि, आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम्, अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः, साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः, क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः, नमो ब्रह्मस्वरूपिणे, अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात्, अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं, दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि, आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम्, अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः, साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः, क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः, नमो ब्रह्मस्वरूपिणे, अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात्, अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं, दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि। आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम्। अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः। क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे। अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात् अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि। आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम्। अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः। क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे। अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात् अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि। आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम्। अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः। क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे। अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात् अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि, आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम्, अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया, सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः, साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः, क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे, अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया, तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात्, अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया, तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि, आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम्, अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया, सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः, साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः, क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे, अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया, तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात्, अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया, तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि, आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम्, अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया, सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः, साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः, क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे, अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया, तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात्, अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम् अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात् अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम् अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात् अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम् अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु। पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात् अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम् अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः। क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात् अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम् अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः। क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि। नमः स्वधाय पितृभ्यः नमो ब्रह्मस्वरूपिणे अनुग्रहं कुरुध्वन्तु क्षम्यतां मे पितामहाः। अज्ञानदोषकृत्येषु यद्भवद्भिः कृतं मया तत्सर्वं क्षन्तुमर्हन्तु पितरः स्वधया नमः। श्रद्धया यत्कृतं कर्म तर्पणं दानमादरात् अल्पं वा यदि तद्भक्त्या तदपि स्वीकुरुत्पितः। भक्तिहीनं च यत्कर्म प्रमादेन कृतं मया तत्सर्वं क्षन्तुमर्हन्ति पितरः स्वधया नमः। नित्यं स्मरामि युष्माकं स्नेहसिक्तं पुरातनं दत्तं शिक्षितमन्नं च तस्मात् त्वं क्षन्तुमर्हथ। सर्वेषां जीवितेष्वेव पितरः सन्तु मे हृदि आशिः सदा प्रयच्छन्तु पितरः स्वधया नमः। ममायुष्यं सदा शुद्धं पितरः कुरुतां शुभम् अनुग्रहं ददन्तु मे क्षन्तुमर्हन्तु मे परम्। श्रद्धाभावेन यत्कर्म तर्पणं वा कृतं मया सर्वमेव क्षम्यतां मे पितरः स्वधया नमः। भवद्भिः प्रेषितोऽहं च धर्ममार्गेण नित्यशः साधुसङ्गे निवेश्यन्तु पितरः स्वधया नमः। सर्वेभ्यः पितृभ्यश्च नमो नमः पुनः पुनः। क्षन्तुमर्हन्तु सर्वेषु पापेषु मम जन्मनि।